अभिवादये अहमस्मि गवीषद्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः मध्यप्रदेशस्य प्रवासक्रमः। अद्य कूनो राष्ट्रियोद्याने सहरिया जनजातिसदस्यान् समेत्य चित्रकान् वीक्षकैः अथ कार्यकर्तृगणेन सह कुर्यात् संवादम्। भारतस्य अध्यक्षतायां ब्रिक्स राष्ट्रिय सुरक्षा परामर्शदातॄणाम् उपवेशनमद्य दिल्ल्यां जायेत। राष्ट्रिय सुरक्षा समाह्वानानां परिवर्तमाने स्वरूपे सुरक्षाक्रमे च नूतन प्रविधिक्रमेषु भवेत् विशिष्टा चर्चा। पश्चिमबंगालराज्ये भाजपा प्रशासनस्य प्रथमम् अर्थसंकल्पनापत्रम् अद्य विधानसभायां भवेत् उपस्थापितम्। उद्घोषणासु भवेत् समेषामपि दृष्टिः। स्विट्जरलैंड देशे प्रवर्तमानायाः संयुक्तराज्य अमेरिका ईरान देशयोः शान्तिवार्तायाः समारम्भः अवसादयुतः। इस्राएल देशस्य लेबनान इत्यत्र प्रवर्तमानेषु आक्रमणेषु सत्सु ईरान देशेन पिहितः स्ट्रेट ऑफ हॉर्मुज इत्येतत्। ट्रम्प इत्यसौ उक्तवान् ईरान देशः हिजबुल्लाह समर्थनं सर्वथा निराकुर्यात्। फीफा विश्व चषक प्रतियोगितायां बेल्जियम ईरान अथ उरुग्वे केप वर्डे इत्येतेषां दलानां समानाङ्कार्जनक्रमः दृष्टिङ्गतः। स्पेन दलेन सौदी अरब दलं 4-0 इति गोलाङ्कान्तरालेन पराभूतम्। नवदिल्ल्याम् अद्य प्रभृते ब्रिक्स समूहवर्ति देशानां राष्ट्रिय सुरक्षा परामर्शदातॄणां द्विदिवसीयोपवेशनं समारभते। एतस्य उपवेशनस्य अध्यक्षतां राष्ट्रिय सुरक्षा परामर्शदाता अजित डोभालः कुर्यात्। उपवेशने आंकिकीय संकटपरं विषयम् अथ कृत्रिमबुद्धिमत्तायाः सुरक्षितोपयोगं समेत्य विभिन्नेषु पारम्परिकेतर सुरक्षागतेषु समाह्वानेषु चर्चा जायेत। एतस्मिन् उपवेशने भारत, ब्राजील, चीन, रशिया, दक्षिणाफ्रीका देशान् समेत्य ब्रिक्स समूहस्य 11 संख्याकानां सदस्यदेशानां सुरक्षा प्रमुखाः भागं स्वीकुर्युः। चीन देशस्य विदेशमन्त्री वांग यी इत्यसौ अपि उपवेशने एतस्मिन् सम्मिलितः भवेत्। अवधातव्यमस्ति यत् भारतं चतुर्थवारं ब्रिक्स इत्येतस्य अध्यक्षतां विदधाति इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या मध्यप्रदेशस्य यात्रावधौ अद्य कूनो इत्याख्ये राष्ट्रियोद्याने सहरिया जनजातेः सदस्यैः, पर्यटन मार्गदर्शकैः, चित्रकान् वीक्षकैः अथ कूनो क्षेत्रस्य कार्यकर्तृगणेन साकं संवादं साधयेत्। इतः पूर्वं ह्यः राष्ट्रपतिवर्या कूनो राष्ट्रियोद्यानस्य भ्रमणं कृतवती। तत्र असौ राष्ट्रियोद्यानस्य चित्रकप्रबन्धनक्षेत्रस्य अवलोकनम् अपि कृतवती। तस्यै चित्रकपरियोजना सम्बद्धे विषये वनमण्डलाधिकारिभिः सूचना प्रदत्तं गताः। मध्यप्रदेशस्य जबलपुरस्थितस्य रानी दुर्गावती विश्वविद्यालयस्य 36तमे दीक्षान्तसमारोहे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या सम्मिलिता अभवत्। एतस्मिन् अवसरे राष्ट्रपतिवर्या मेधाविच्छात्रेभ्यः पदकानि उपाधीन् च प्रदत्तवती। एतस्मिन् अवसरे समारोहं सम्बोधयन्ती राष्ट्रपतिवर्या जनजातीयसमुदायस्य आर्थिक-सामाजिक-शक्तीकरणार्थं प्रशासनस्य प्रतिबद्धतां रेखाङ्कितवती। एतेन साकमेव असौ कथितवती यत् विकसितभारतस्य लक्ष्यप्राप्तौ जनजातीयसमाजस्य सहभागिता अत्यावश्यकी अस्ति इति। प्रत्येक व्यक्ति जो पीछे रह गए उनको आगे लाना शायद सर्वांगीण विकास होगा और 2047 का सपना शायद इससे ही परिपूर्ण होगा। शिक्षा ही किसी भी व्यक्ति या समुदाय के विकास का सबसे प्रभावी माध्यम। इसीलिए जनजातीय समुदाय के शैक्षणिक विकास के लिए प्रयास करना बहुत महत्वपूर्ण है।
अनुक्रमं जनजातीय ज्ञानस्य अथ शिल्पपरम्परायाः अध्ययनं समस्तदेशवासिभ्यः उपयोगी अस्ति इति राष्ट्रपतिवर्या प्रतिपादितवती। अनया सबलं वचनविशेषं निरूपितं यत् एषा परम्परा न केवलं सांस्कृतिकन्यासत्वेन विराजते, प्रत्युत ज्ञानकौशलयोरपि महत्त्वपूर्णा साधना अस्ति एषा इति। जनजातीय ज्ञान एवं शिल्प परंपरा का व्यापक स्तर अध्ययन सभी देशवासियों के लिए लाभदायक होगा। उच्च शिक्षण संस्थान विद्यार्थियों को शिक्षा प्रदान करने के साथ साथ नवाचार और अनुसंधान के प्रमुख केंद्र भी होते हैं। ये अत्यंत प्रसन्नता की बात है कि आज दीक्षांत समारोह में स्वर्ण पदक पाने वाले विद्यार्थियों में बेटियों की संख्या बहुत अधिक। ये हमारी बेटियों के निरंतर आगे बढ़ने के संकल्प और देश के सर्वांगीण विकास का प्रतीक। ह्यः अंतर्राष्ट्रीय योग दिवसावसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या मध्यप्रदेशस्य जबलपुरस्य गैरिसन ग्राउंड इत्याख्ये क्रीडाङ्गणे योगाभ्यासं कृतवती। तया सह राज्यस्य राज्यपालः मंगुभाई पटेलः अथ मुख्यमंत्री डॉ मोहन यादवः अपि समुपस्थितौ आस्ताम्। सर्वे अपि तत्र मिलित्वा सामूहिकं योगाभ्यासं कृतवन्तः। प्रधानमंत्री नरेंद्र मोदी ह्यः कोलकाता नगरस्थिते रेड रोड इत्यत्र 12 क्रमिकस्य अंतर्राष्ट्रीय योग दिवसस्य राष्ट्रीय आयोजनस्य नेतृत्वं कृतवान्। प्रधानमन्त्रिणा तत्र सहस्राधिकैः योगाभ्यासकर्तृभिः सह योगाभ्यासः कृतः। स्वस्थायुषे योगः इत्येतं विषयम् आधृत्य ऐषमः अंतर्राष्ट्रीय योग दिवसः आचरितं गतः। शारीरिकस्वास्थ्येन सह मानसिककल्याणं भावनात्मिकीं दृढतां च सम्पादयितुं योगस्य भूमिका अनेन विषयेण समङ्किता जाता। प्रधानमन्त्रिवर्यः एतदवसरे स्वास्थ्याय ऊर्जासंवलिताय च जीवनाय योगस्य माहात्म्यं ख्यापितवान्। योगः केवलं व्यक्तिगत शान्त्यर्थमेव न अपितु वैश्विक शान्त्यर्थमपि महत्त्वपूर्णम् अस्ति इति प्रधानमन्त्रिणा उद्घोषितम्। असौ कथितवान् यत् योगः समीचीनस्य असमीचीनस्य च मिथः बोधं कारयति इति। योग के विषय में युक्त चेष्टस्य कर्मसु कहा गया है, यानी हमें क्या करना चाहिए, क्या नहीं करना चाहिए, इसका बोध। ये बोध हमारे जीवन में शांति का स्रोत तो बनता ही है, इससे विश्व शांति का मार्ग भी खुलता है। इसलिए योग आज केवल हमारी पर्सनल लाइफस्टाइल के लिए जरूरी है इतना ही नहीं है, योग दुनिया के बेहतर भविष्य के लिए एक आवश्यकता भी है। उपराष्ट्रपतिः सीपी राधाकृष्णन्वर्यः अपि अंतर्राष्ट्रीय योग दिवसावसरे लेह इत्यत्र आयोजिते योगकार्यक्रमे सम्मिलितः अभवत्। लेहस्थिते स्पेतोक् पदकन्दुक क्रीडाङ्गणे आयोजिते सामूहिके योगकार्यक्रमे असौ सहभागितां कृतवान्। उपराज्यपालः विनयकुमार सक्सेनः अपि तेन सह योगाभ्यासं कृतवान्। एतस्मिन् अवसरे उपराष्ट्रपतिवर्यः कथितवान् योगः तादृशः पद्धतिरूपः अस्ति यः शरीरं पोषयति, मनः शान्तं करोति अथ आत्मनः ऊर्ध्वगतिं कारयति। योगार्थम् आप्यमानां स्वीकृतिम् आलक्ष्य अस्मासु विशेषगौरवानुभूतिः भवितव्या इति। लोकसभाध्यक्षः ओम बिरला इत्यसौ भाजपा इत्येतस्य दलस्य सांसदः रविशंकर प्रसादः अथ राज्यसभायाः उपसभापतिः हरिवंशवर्यः ऐषमः अन्ताराष्ट्रीय योग दिवसस्य अवसरे नवदिल्ल्याम् आयोजिते सामूहिककार्यक्रमे सम्मिलिताः अभवन्। एतस्मिन् अवधौ लोकसभाध्यक्षेण स्वकीये सम्बोधने अभिव्यक्तं यदा समयः अशान्तः भवति तदा मनःशान्त्या सममेव दिनचर्यायाः अथ धैर्यस्य स्थापनार्थं योगः अत्यावश्यकः स्वीकरणीयः च प्रकल्पः भवति इति। पश्चिमबङ्गालराज्ये भाजपा इत्येतस्य दलस्य नवप्रशासनम् अद्य विधानसभायां प्रथमम् अर्थसङ्कल्पनापत्रम् उपस्थापितं कुर्यात्। तत्र उद्घोषणासु समेषामपि दृष्टिः भवेत् इति अवधानयोग्यः विषयः।
मध्यप्रदेशस्य रायसेन जनपदे आयोजितायां कृषकसम्मेलनपरायां प्राकृतिककृषिकार्यशालायां केन्द्रीयकृषिकल्याणमन्त्री शिवराजसिंह चौहानः कृषकाणां महिलानाम् अथ निर्धनपरिवाराणां कल्याणार्थं केन्द्रराज्यप्रशासनयोः विभिन्नयोजनानां सविस्तरं वर्णनं कृतवान्। शिवराजसिंह चौहानः तत्र सविश्वासम् अभिव्यक्तवान् यत् पश्चिमबङ्गालराज्ये विकासस्य नवसूर्योदयः भवेत् इति। अन्तर्राष्ट्रीय योग दिवसमालक्ष्य देशे किं वा विदेशेषु अपि अत्युत्साहः दृष्टिङ्गतः। एतस्मिन्नेव क्रमे रियाद् इत्यत्र 500-अधिकाः जनाः एकत्रीभूय अन्तर्राष्ट्रीय योगदिवसम् आचरितवन्तः। सौदी अरब देशे योगस्य वर्धमानां लोकप्रियताम् एतत् दर्शयति, सहैव स्वास्थ्य संरक्षणार्थं योगस्य भूमिकामपि दृढयति। कार्यक्रमस्य अवधौ भारतस्य राजदूतः डॉ सुहेल एजाज खान इत्यसौ योगस्य व्यापकलोकप्रियतां विज्ञापितवान् अथ शारीरिक-मानसिक-भावनात्मकरूपेण योगस्य सत्प्रभावान् अपि तत्र विवर्णितवान्। स्विट्जरलैंड देशे प्रवर्तमानायाः संयुक्तराज्यामेरिका ईरान देशयोः शान्तिवार्तायाः अवसादयुतः समारम्भः दृष्टिङ्गतः। इस्राएल देशस्य लेबनान इत्यत्र प्रवर्तमानेषु आक्रमणेषु सत्सु ईरान देशेन स्ट्रेट ऑफ हॉर्मुज इत्येषः मार्गः पिहितः। संयुक्तराज्यामेरिका देशस्य राष्ट्रपतिः ट्रम्प इत्यसौ उक्तवान् यत् ईरान देशः हिजबुल्लाह समर्थनं सर्वथा निराकुर्यात् इति। फीफा विश्वचषक प्रतियोगितायां बेल्जियम ईरान अथ उरुग्वे केप वर्डे इत्येतेषां दलानां समानाङ्कार्जनक्रमः दृष्टिङ्गतः। स्पेन दलेन सौदी अरब दलं 4-0 इति गोलाङ्कान्तरालेन पराभूतम्। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।